अथ तन्त्राख्यः षष्ठाध्यायः। अस्त्यात्मानास्तित्वसाधनाभावात् देहादिव्यतिरिक्तोऽसौ वैचित्र्यात् षष्ठी व्यपदेशादपि न शिलापुत्रवद्धर्मी ग्राहकमानबाधात् अत्यन्तदुःखनिवृत्त्या कृतकृत्यता। यथा दुःखात् क्लेशः पुरुषस्य न तथा सुखादभिलाषः कुत्रापि कोऽपि सुखीति तदपि दुःखशबलमिति दुःखपक्षे निक्षिपन्ते विवेचकाः। सुखलाभाभावात् पुरुषार्थत्वमिति चेन्न द्वैविध्यात् निर्गुणत्वमात्मनो असङ्गत्वादिश्रुतेः परधर्मत्वेऽपि तत्सिद्धिरविवेकात् अनादिरविवेकोऽन्यथा दोषद्वयः प्रसक्तेः। न नित्यः स्यादात्मवदन्यथा अनुच्छितिः प्रतिनियतकारणनाश्यत्वमस्य ध्वान्तवत्। अत्रापि प्रतिनियमो अन्वयव्यतिरेकात् प्रकारान्तरासम्भवादविवेक एव बन्धः। न मुक्तस्य पुनर्बन्धयोगोऽप्यनावृत्तिश्रुतेः अपुरुषार्थत्वमन्यथा अविशेषापत्तिरुभयोः। मुक्तिरन्तराय ध्वस्तेर्न परः तत्राप्यविरोधः। अधिकारित्रैविध्यान्न नियमः दाढ्यर्थमुत्तरेषाम्। स्थिरसुखमासनमिति न नियमः ध्यानं निरविषयं मनः। उभयथाप्यविशेषश्चेन्नैवमुपरागनिरोधाद्विशेषः। निसङ्गेऽप्युपरागो अविवेकात् जवास्फटिकयोरिव नोपरागः किन्त्वभिमानः। ध्यानधारणाभ्यासवैराग्यादिभिः तन्निरोधः। लयविक्षेपयोर्व्यावृत्त्येत्याचार्यः। न स्थाननियमश्चित्तप्रसादात् प्रकृतेराद्योपादानतान्येषां कार्यत्वश्रुतेः। नित्यत्वेऽपि नात्मनो योग्यत्वाभावात् श्रुतिविरोधान्न कुतर्कापसदस्यात्मलाभः। पारम्पर्येऽपि प्रधानानुवृत्तिरणुवत् सर्वत्र कार्यदर्शनाद्विभुत्वम्। गतियोगेऽप्याद्यकारणता हानिरणुवत् प्रसिद्धाधिक्यं प्रधानस्य न नियमः। सत्त्वादीनाम् अतद्धर्मत्वं तद्रूपत्वात् अनुपभोगेऽपि पुमर्थं सृष्टिः प्रधानस्य उष्ट्रकुम्कुं वहनवत्। कर्मवैचित्र्यात् सृष्टिवैचित्र्यं साम्यवैषम्याभ्यां कार्यद्वयं विमुक्तबोधान्न सृष्टिः प्रधानस्य लोकवत्। नान्योपसर्पणेऽपि मुक्तोपभोगो निमित्ताभावात् पुरुषबहुत्वं व्यवस्थातः।
उपाधिश्चेत्तत्सिद्धौ पुनरद्वैतम् द्वाभ्यामपि प्रमाणविरोधः द्वाभ्यामप्यविरोधान्न पूर्वमुत्तरं च साधकाभावात् प्रकाशतस्तत्सिद्धौ कर्मकर्तृविरोधः जडव्यावृत्तो जडं प्रकाशयति चिद्रूपः न श्रुतिविरोधो रागिणां वैराग्याय तत्सिद्धेः जगत्सत्यत्वमदुष्टकारणजन्यत्वात् बाधकाभावात् प्रकारान्तरासंभवात् सदुत्पत्तिः अहंकारः कर्ता न पुरुषः चिदवसाना भुक्तिः तत्कर्मार्जितत्वात् चन्द्रादिलोकेऽप्यावृत्तिर्निमित्तसद्भावात् लोकस्य नोपदेशात् सिद्धिः पूर्ववत् पारम्पर्येण तत्सिद्धौ विमुक्तिः श्रुतिः गतिश्रुतेश्च व्यापकत्वेऽप्युपाधियोगाद् भोगदेशकाललाभो व्योमवत् अनधिष्ठितस्य पूतिभावप्रसङ्गान्न तत्सिद्धिः अदृष्टद्वारा चेदसम्बद्धस्य तदसम्भवाज्जलादिवदङ्कुरे निर्गुणत्वात् तदसम्भवादहङ्कारधर्माह्येते विशिष्टस्य जीवत्वम् अन्वयव्यतिरेकात् अहङ्कारकर्तृधीना कार्यसिद्धिनेश्वराधीना प्रमाणाभावात् अदृष्टोद्भूतिवत्समानत्वम् महतोऽन्यात् कर्मनिमित्तः प्रकृते स्वस्वामिभावोऽप्यनादिर्बीजाङ्कुरवात् अविवेकनिमित्तो वा पञ्चशिखः लिङ्गशरीरनिमित्तक इति सनन्दनाचार्यः यद्वा तद्वा तदुच्छितिः पुरुषार्थस्तदुच्छितिः पुरुषार्थः इति कपिलमुनिविरचिते साङ्ख्यसूत्रपाठे षष्ठस्तन्त्राध्यायः समाप्तः इति साङ्ख्यदर्शनम् हरिः ॐ।